ओम श्री गुरुभ्यो नमः हरिः ओम ओम यज्ञस्य हि स्थऋत्विजासस्नेवाजे एषु कर्मसु इन्द्रा आग्नीतस्य बोधतं तोषासा आरथया वा आनारुत्रहणा पराजिता इन्द्रा आग्नीतस्य बोधतम् इदं वा आम्मदिरं मध्वदुक्षन्नद्रिभिर्नराः इन्द्रा आग्नीतस्य बोधतम् जुषेथा यज्ञमिष्टये सुतं सोमं सदस्तुते इन्द्रा आग्नि आगतन्नरा इमा जुषेथां सवनायेभिर्हव्यान्यूहथुः इन्द्रा आग्नि आगतन्नरा इमाङ्गा यत्र वर्तनिञ्जुषेथा सुष्टुतिं मम इन्द्रा आग्नि आगतन्नरा प्रातर्यावभिरागतं देवेभिर्जेन्यावसो इन्द्रा आग्नि सोमपेतये श्यावाश्वस्य सुन्वतोत्रे एणां शृणुतं हवम् इन्द्रा आग्नि सोमपेतये एवा वा आमह्व ऊतये यथा हुवन्तमेधिराः इन्द्रा आग्नि सोमपेतये आहं सरस्वते वतोरिन्द्राग्न्योरवो अवृणे याभ्या आङ्गा यत्र मृच्यते ॐ शान्तिः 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 हरिः ॐ।